प्रियंका राय। अहम केन्द्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसरे शिक्षाशास्त्री प्रथम वर्षे पठामि। मम अनुक्रमाङ्कः भवति 4+100। इदानीम् अहं मम तृतीयपत्र शास्त्रशिक्षणस्य प्रामाण्यविचारविषये किञ्चित् वदामि। आदौ प्रामाण्यविचारः। प्र उपसर्गपूर्वकं मा धातोः करणे ल्युट् प्रत्यये कृते सति प्रमाणशब्दः सिद्धः भवति, यस्य अर्थः प्रमायाः करणं साधनं वा वर्तते। तर्कभाष्यकारेण प्रमाणं लक्षितं प्रमाकरणम् इति प्रमाणम्, अर्थात् प्रमायाः करणं प्रमाणम् इति उच्यते। कार्यं प्रति यत् असाधारणं कारणं भवति तत् कारणम् इति कथ्यते। अनन्तरं प्रामाण्यं। यत् वस्तु यत् धर्मेण युक्तं भवति तस्मिन् वस्तुनि तस्य धर्मस्य विशेषणरूपेण ज्ञानं प्रामाण्यं वर्तते। इदमेव ज्ञानं प्रमा उच्यते। उदाहरणत्वेन रजतरूपवस्तु रजतत्वधर्मेण युक्तं भवति, अतः तस्मिन् रजते रजतत्वधर्मस्य विशेषणरूपेण ज्ञानं प्रामाण्यं वर्तते। इदमेव ज्ञानं प्रमा इत्युच्यते। अतः रजते इदं रजतत्वम् अस्ति इति ज्ञानं प्रमा भवति। अनन्तरम् अप्रामाण्यं। यत् वस्तु यत् धर्मेण युक्तं न भवति तस्मिन् वस्तुनि तस्य अविद्यमानस्य धर्मस्य विशेषणरूपेण ज्ञानम् अप्रामाण्यं वर्तते। इदमेव ज्ञानम् अप्रमा भवति। यथा शुक्तिरूपवस्तु रजतत्वधर्मेण युक्तं न भवति, अतः तस्मिन् शुक्तिरूपवस्तुनि अविद्यमानस्य रजतत्वधर्मस्य विशेषणरूपेण ज्ञानम् अप्रामाण्यं भवति। इदमेव ज्ञानम् अप्रमा इति उच्यते। अतः शुक्तौ इदं रजतम् अस्ति इति ज्ञानम् अप्रमा वर्तते। अनन्तरं प्रमाणं। ज्ञानं, प्रमितिः, विद्या, यथार्थानुभवः इत्यादयः शब्दाः प्रमायाः यथार्थपर्याये वर्तन्ते। प्रमायाः यत् साधनं करणं वा भवति तत् प्रमाणम् इति उच्यते। अर्थात् यद्द्वारा प्रमायाः ज्ञानस्य वा प्राप्तिः भवति तत् प्रमाणम् इति उच्यते।